सुखादिज्ञानेषु अव्याप्तेः अहेतुः इति चेत् तत्र वदति इन्द्रियार्थ संप्रयोगजत्वं सुखादिज्ञानेषु अपि वर्तते। अतः इदम् अव्याप्तं। कः आशयः? इंद्रियार्थ संप्रयोगजत्वं विद्यमान उपलम्भनत्वे इंद्रियार्थ संप्रयोगजत्वं हेतुः इत्युक्तम्। तत्र वदति सुखादि ज्ञानं वर्तते। सुखादि ज्ञानमपि प्रत्यक्षमेव। तत्र इंद्रियार्थ संप्रयोगजन्यत्वं इंद्रियार्थ सन्निकर्षजन्यत्वं नास्ति किल इति चेत् तत्र वदति तेषामपि मनस्संज्ञक इंद्रिय संप्रयोगजत्वात्। तेषामपि मनस्संज्ञकं यदि इन्द्रियं तत् संप्रयोगजन्यत्वं वर्तते। इंद्रियार्थ सन्निकर्षजन्यत्वं सुखादि ज्ञाने अव्याप्तमिति न वक्तव्यं। सुखादि ज्ञाने अपि इंद्रियार्थ सन्निकर्षजन्यत्वं वर्तते। अपि च मनः इति वस्तु वर्तते इत्यत्र सुखादि ज्ञानमेव प्रमाणम्। इदं तु साक्षात्कारे सुखादीनां करणं मन उच्यते इति कारिकावल्याम् उक्तं। तदेव अत्र वदति अपरोक्ष अवभास ज्ञानस्य इन्द्रियाधीनतया। ज्ञानं तावत् अपरोक्ष अवभास रूपं वर्तते। अपरोक्ष अवभासं नाम अपरोक्ष रूपम्। अपरोक्ष अवभास रूपस्य ज्ञानस्य इन्द्रियाधीनतया रूपादि ज्ञानेषु व्याप्ति दर्शनात्। पश्यतु, रूपादि ज्ञानम् अपरोक्ष अवभासः। तच्च रूपादि ज्ञानम् इन्द्रियजन्यम् इति अस्माभिः दृष्टम्। सुखादि ज्ञानमपि अपरोक्ष अवभासः। तस्यापि इन्द्रियजन्यत्वं वक्तम्, इन्द्रियजन्यत्वं वक्तव्यं। तच्च इन्द्रियं चक्षुरादिकं न भवति इति कृत्वा, चक्षुरादिकं न भवति इति कृत्वा सुखादि विषयम् अपरोक्ष ज्ञानम् इन्द्रियम् अनुमापयति। सुखादि विषयकम् अपरोक्ष ज्ञानं किंचित् इन्द्रियम् अनुमापयति। तच्च इन्द्रियं मनः इति। तत्र चक्षुरादीनाम् असंभवात् तेभ्यः अन्यद् अवतिष्ठते। चक्षुरादिषु अनन्तर्भावात् चक्षुरादि भिन्नं किंचित् इन्द्रियं भवति। तच्च इन्द्रियं मनः। अत्र मनो विषये महान् विचारः वर्तते। मीमांसकानां सिद्धान्तः कश्चन वर्तते, नैयायिकानां सिद्धान्तः कश्चन वर्तते, अन्येषामपि तत्र तत्र सिद्धान्तः वर्तते। वेदान्तिनाम् अभिप्रायः कश्चन वर्तते। वेदान्तिषु अपि मतभेदः वर्तते। अस्तु, अत्र कश्चित् नित्यद्रव्यगत विशेषगुणत्वात् सुखादीनां द्रव्यान्तर संयोगजत्वं पार्थिव परमाणुगत रूपादीनाम् अग्निसंयोगजत्व दर्शनम् यच्च द्रव्यान्तरं तन्मनः इत्याह। कश्चन एवम् उक्तवान्, नित्यद्रव्ये यः विशेषगुणः वर्तते सः विशेषगुणः द्रव्यान्तर संयोगजन्यो दृष्टः। पश्यतु, पार्थिव परमाणु रूपादिकं भवति। पार्थिव परमाणुगत रूपादिकम् अग्निसंयोगजन्यम्। अतः तत्र यथा अग्निरूपं द्रव्यान्तरम् आश्रीयते तद्वत् सुखादीनां विषये द्रव्यान्तरं भवति मनः इति। तत्र वदति तन्मयुक्तम् इति। अत्र पश्यन्तु, पार्थिव परमाणूनां रूपादिः अग्निसंयोगेन जायते इत्यत्र विवादो नास्ति। परन्तु पार्थिव परमाणूनां रूपादि अग्निसंयोगेनैव जायते वा इति कश्चन प्रश्नः भवेत्। पटादिकम् अस्ति, तत्रापि परमाणवः भवन्ति। तेषां परमाणूनां रूपादिः अग्निसंयोगेन न जायते। अग्निसंयोगे सति पटो दग्धो भवति। तद् तात्पर्यं किमिति चेत् तत्र पृथिवीत्वरूपजातिः परमाणुषु वर्तते। परमाणुषु पृथिवीत्वव्याप्य जातिः कापि अपि नास्ति। पश्यतु, द्रव्यत्वम् इति जातिः परमाणुषु वर्तते। द्रव्यत्वम् इति जातिः परमाणुषु वर्तते। एवं पृथिवीत्वं, वायुत्वं, जलत्वं, तेजस्त्वम् इति जातयः अपि वर्तन्ते।
परंतु घटत्व पटत्व आदि जातयः परमाणुषु न सन्ति। द्रव्यत्व व्याप्य व्याप्य जातेः परमाणुषु अस्वीकारात् पट परमाणवः घट परमाणवः इति भेदः नास्ति। ज्ञायते वा? एवञ्च परमाणवः पृथ्वी परमाणवः इति केचन, तेषु अग्निसंयोगेन रूपादि परावृत्तिः भवति, तत्र विवादो नास्ति इति मन्तव्यम्। तत् कस्यचित् मतं खण्डयति। शरीरं हि भोगायतनं, भोगस्य सुखदुःखादि अनुभवस्य शरीरम् अवच्छेदकं भवति, स्थानं भवति। किञ्च तस्य भोगायतनत्वम् अन्यत् तत् संयोगापेक्ष सुखाद्युत्पत्तेः अशितपीताद्याधारत्वाच्च न बहिः शरीरात् सुखाद्युत्पत्ति। अतः शरीर संयोगादेव सिद्धेः न द्रव्यांतर अनुमानम्। तत्र भोगायतनं शरीरमेव भवति। एवञ्च द्रव्यांतर संयोगः अनुमातव्यश्चेत् शरीर संयोगः अनुमातव्यः, द्रव्यांतर संयोगः अनुमातव्यश्चेत् शरीर संयोगः अनुमातव्यः। किञ्च तस्य भोगायतनत्वम् अन्यत्, तत्र शरीरस्य भोगायतनत्वं नाम किं? शरीर संयोगापेक्षया सुखादिकम् उत्पद्यते इति यदस्ति तदपेक्षया अन्यत् भोगायतनत्वं किमपि नास्ति। शरीर संयोगापेक्षया सुखदुःखादिकम् उत्पद्यते इत्यपेक्षया अन्यत् भोगायतनत्वं विवक्तुं न शक्यते। किञ्च शरीरम् अशित पीतादि आधारभूतं वर्तते। कोऽर्थः इति चेत् भुक्तं पीतं सर्वं शरीरे किल वर्तते। अतः यत्र अशित पीताद्याधारत्वं वर्तते तत्रैव सुखदुःखादिकं जायते। तत्र तस्य किञ्चित् अशितं वर्तते, पीतं वर्तते, तेन सुखं भवति, तेन कदाचित् दुःखं भवति। तत्र एवञ्च यत्र कारणम् अस्ति तत्रैव कार्यमपि वक्तव्यम्। अशितपीड आधारत्वं शरीरस्य भवति चेत् तत्र सुखादिकं तु वक्तुं न शक्यते। तत्सम्बन्धेन आत्मनि सुखादिकं वक्तव्यम्। अतः शरीर संयोगादेव सिद्धेः न द्रव्यांतर अनुमानम्। शरीर संयोगादेव अपेक्षितं सिद्ध्यति चेत् द्रव्यांतरं किमर्थम् अनुमातव्यम्? किञ्च पार्थिव गुणानामेव द्रव्यांतर संयोगापेक्षा दृष्टा न, द्रव्यमात्र गुणानां पार्थिव गुणानामेव अग्नि संयोगापेक्षा दृष्टा भवद्रीत्यापि। सर्वस्यापि द्रव्यस्य गुणानां द्रव्यांतर संयोगापेक्षा न दृष्टा। तेजस् संयोग एव च कारणतया दृष्टः न द्रव्यमात्र संयोगः। ते वदति तेजस् संयोगः कारणं भवति, द्रव्यमात्र संयोगः न कारणम्। अतः भवता तेजस् संयोग एव कारणं, द्रव्यमात्र संयोगः न कारणम्। एवञ्च मनस् संयोगः कारणम् इति कथनं कथं युज्यते? व्याप्तिः द्रव्यांतर संयोग जन्यत्वेन दृष्टा वर्तते, अस्तु, परन्तु इदमपि व्याप्तिग्रहणं वर्तते, अग्निरूप द्रव्यांतर संयोग जन्यत्वमेव अस्ति। अतः मनः पदार्थः एवं रीत्या न सिद्ध्यति। मनसो लिंगं सुखादि अपरोक्ष ज्ञानमेव। सुखादीनाम् अपरोक्ष ज्ञानं किंचित् इंद्रियजन्यं तच्च इंद्रियं मनः। किं पुनः इंद्रिय लक्षणं? चक्षुरादिषु मनसि च अनुस्यूतं, चक्षुरादिषु मनसि च अनुस्यूतं इंद्रिय लक्षणं किम् इति प्रश्नः उच्यते। यत् संप्रयुक्ते अर्थे विशदावभासं विज्ञानं जनयति तत् इंद्रियम् इत्युच्यते। यत् संप्रयुक्ते अर्थे विशदावभासं विज्ञानं जनयति तत् इंद्रियम् इत्युच्यते। अवगतं वा? तत्र यत् सन्निकृष्टे पदार्थे विशदावभासं, यत् इति व्यस्तं, यत् संयुक्ते अर्थे विशदावभासं विज्ञानं जनयति तत् इंद्रियं। तत् द्विविधं, बाह्यम् आभ्यन्तरं च। बाह्यं पंचविधं, घ्राण रसन चक्षुः त्वक् श्रोत्रात्मकम्, आन्तरं तु एकं मनः। स्पष्टम्।
मनः आन्तरम् इन्द्रियं भवति। तत्र आद्यानि चत्वारि च पृथिव्यप् तेजो वायु प्रकृतीनि इति अक्षपाद दर्शनवत् अभ्युपगम्यन्ते। आद्यानि चत्वारि पृथिवी अपु तेजो वायु प्रकृतीनि घ्राण रसन चक्षु त्वक् रूपाणि इन्द्रियाणि पृथिव्यप् तेजो वायु प्रकृतिकानि इति अक्षपाद दर्शनवत् अभ्युपगम्यन्ते। अक्षपाद दर्शनं न्याय दर्शनवत् अंगीक्रियते। श्रोत्रं तु आकाशात्मकं तैः अभ्युपगतं। श्रोत्रं आकाशात्मकं तैः स्वीकृतं। वयं तु इदं न स्वीकुर्मः। दिशश्रोत्रम् इति दर्शनात् दिग्भागमेव कर्णशुष्कल्यवच्छिन्नं श्रोत्रम् आचक्षुमहे। दिशश्रोत्रम् इति श्रुतिः वर्तते, तैत्तिरीय यजुर्वेदे वर्तते। तत्र कर्णशुष्कल्यवच्छिन्नं दिग्भागं श्रोत्रं वयम् आचक्ष्महे। तत्र वार्तिकस्य व्याख्याता सुचरितमिश्रः श्रोत्रम् आकाशात्मकम् इति आह। श्लोकवार्तिकस्य सुचरितमिश्रव्याख्यानं वर्तते, प्रामाणिकं व्याख्यानं, प्राचीनं व्याख्यानं। स च श्रोत्रम् आकाशात्मकम् इति वदति, परन्तु पार्थसारथिमिश्रः कर्णशुष्कल्यवच्छिन्नं दिग्विशेषं श्रोत्रम् आचष्टे। मनस्तु पृथिव्यादीनाम् अन्यतमम् अथवा तेभ्यः अन्यद्वा भवतु सर्वथा मनः अस्ति। कः अभिप्रायः इति चेत् नैयायिकरीत्या पश्यामः। नैयायिकाः किं वदन्ति? मनः परमाणुरूपम् इति वदन्ति, अणुस्वरूपम् इति वदन्ति नैयायिकाः। नैयायिकमते मनः अणुस्वरूपं, परन्तु प्रसिद्धाः ये परमाणवः सन्ति तेभ्यः परमाणुभ्यः भिन्नमेव भवति मनः। अतएव परमाणुरूपम् इति तर्कसङ्ग्रहे परमाणोः रूपमिव रूपम् इति यस्य तत् इति विग्रहः कृतः। तत्र रूपमिव रूपम् इति तत्र स्वीक्रियते। तथैव दीधितिकारः रघुनाथशिरोमणिः अन्यथा विवृणोति। ये प्रसिद्धाः परमाणवः सन्ति, पृथिव्यप् तेजो वायु परमाणवः, तेष्वेव केचन परमाणवः मनस्संज्ञाः भवन्ति इति तेषाम् अभिप्रायः। परन्तु मीमांसकानां मते मनसः अनुरूपत्वं न स्वीकृतम्। एते मनो वैभववादिनः मनः विभु इति वदन्ति। स विचारः अनन्तरं भवतु। इदानीं पृथिव्यादीनाम् एव अन्यतमात्मकं भवतु मनः, तेभ्यः अन्यद्वा भवतु मनः इति किञ्चित् वस्तु वर्तते। तच्च आत्मतद्गुणेष्वेव स्वतन्त्रं प्रवर्तते। इदं मनः आत्मतद्गुणेष्वेव स्वतन्त्रं प्रवर्तते। मनः इन्द्रियम् आत्मानं गृह्णाति, आत्मनि वर्तमानं ज्ञानादिकं स्वतन्त्रतया गृह्णाति। बहिः वर्तमानं रूपादिकं चक्षुरादिद्वारा गृह्णाति। रूपादिज्ञानेष्वपि तत् चक्षुरादिसहायं प्रवर्तते। एवं अनुमानादिष्वपि लिङ्गादिसहायम्। अनुमानादिष्वपि मनसा अपेक्षा वर्तते, परन्तु लिङ्गादिसाहित्येन प्रवर्तते, न स्वतन्त्रं। ननु अनुमानादीनां मनोजन्यत्वात् तेषाञ्च भूतभविष्यतोरपि प्रवृत्तेः इन्द्रियजन्यत्वं विद्यमानोपलम्भनत्वेन अनैकान्तिकं स्यात्। अनुमानादीनां मनोजन्यत्वं वर्तते। अनुमानादिकं भूतं भविष्यच्च विषयीकरोति। अनुमानप्रमाणं भूते भविष्यति च प्रवर्तते। तर्हि इन्द्रियजन्यत्वं विद्यमानोपलम्भनत्वेन अनैकान्तिकं स्यात्। इन्द्रियजन्यत्वात् विद्यमानोपलम्भनम् इति किल उक्तं सूत्रकारेण। मनोरूप इन्द्रियजन्यत्वम् अस्ति अनिमित्यादौ, परन्तु विद्यमानोपलम्भनत्व अभावः वर्तते। विद्यमानमात्र उपलम्भनत्वं तत्र नास्ति किल इति चेत् न स्यात्। न हि इन्द्रियजन्यत्वं हेतुः। तत्र वदति इन्द्रियजन्यत्वं विद्यमानोपलम्भनत्वे हेतुः इति मया नोक्तम्। इन्द्रियसंप्रयोगजन्यत्वं मनः सन्निकर्षेण
अनिमित्यादिकं न भवति मनसा अनिमित्यादिकं भवेत् मनस्सन्निकर्षजन्यत्वम् अनिमित्यादौ नास्ति न च अनुमाने अतीतायाः भविष्यन्त्या वा वृष्टे अनुमीयमानायाः मनसा संप्रयोगः अस्ति इति अव्यभिचारः इदं पश्यन्तु भविष्यति वृष्टिः मेघोन्नत्या भविष्यति वृष्टिः इति अनुमीयते मेघः उन्नतः भवति चेत् भविष्यति वृष्टिः इति अनुमीयते नद्याः वेगविशेषः तत्र पूराहतत्वम् इत्यादिकं दृष्ट्वा भूता वृष्टिः इति जनाः अनुमिन्वते उभयथापि वृष्टिः भूता भविष्यति भविष्यन्ति च अनुमीयते परन्तु तत्र मनस्संयोगजन्यत्वं नास्ति तदेवं प्रत्यक्षं तावत् अनिमित्तं तत्पूर्वकत्वाच्च अनुमानाद्यपि प्रत्यक्षं यदि अप्रमाणं भवति प्रत्यक्षपूर्वकम् अनुमानादिकमपि अप्रमाणं भवति न हि अगृहीते धर्मे तेन सह कस्यचित् सम्बन्धग्रहणं सम्भवति तत्र धर्मः यदि अगृहीतः भवति तेन सह कस्यचित् सम्बन्धग्रहणं न हि सम्भवति पश्यतु धर्मः यदि प्रत्यक्षो न भवति धर्मः यदि प्रत्यक्षः न भवति तर्हि धर्मः अनुमातुं न शक्यते वह्निः महानसादौ प्रत्यक्षः अतः किं भवति तत्र पर्वते वह्नेः प्रत्यक्षाभावेपि धूमेन अनुमितिः भवति धर्मः प्रत्यक्षः न भवति चेत् कथं धर्मेण सह हेतोः व्याप्तिग्रहणं भवति उपमानमपि दूरभ्रष्टं सादृश्यविषयकत्वात् एतेषां सिद्धान्ते उपमितिः सादृश्यविषयिणी इति स्वीक्रियते नैयायिकाः उपमितिः शक्तिविषयकज्ञानम् इति वदन्ति गवयः गवयपदवाच्यः इति उपमितेः आकारः नैयायिकेन उच्यते तेषां पक्षे उपमितिः शक्तिविषयकज्ञानम् एतेषां पक्षे सादृश्यविषयकज्ञानम् उपमितिः तत्र एतत् सदृशी मदीया गौः इति उपमितेः आकारः एतैः उक्तः अर्थापत्तिः अपि वर्तते धर्मेण विना अनुपपद्यमानस्य कस्यचित् आदर्शनात् असमर्था अर्थापत्तिः अपि असमर्था भवति अर्थापत्तिरपि अप्रमाणं कुतः अर्थापत्तिर्नाम तेन विना किमपि अनुपन्नं चेत् अर्थापत्तिः स्वीक्रियते धर्मेण विना किम् अनुपन्नं पश्यतु देवदत्तस्य रात्रिभोजनं विना पीनत्वे सति दिवा अभोजनम् अनुपन्नं पीनत्वे सति दिवा अभोजनं वर्तते देवदत्तस्य इदं तावत् रात्रिभोजनं विना अनुपन्नं तद्वत् धर्मेण विना किम् अनुपन्नं धर्मेण विना किमपि अनुपन्नम् अस्ति वा इति वदति कुतः नास्ति तत्र धर्मेण विना जगद्वैचित्र्यम् अनुपन्नम् उदयनाचार्यः तथैव किल प्राधान्येन वदति लोके जगद्वैचित्र्यं दृष्टं जगति वैचित्र्यं वर्तते तत्र जनाः एकरूपाः न भवन्ति सुखदुःखादिकं तु भिन्नभिन्नरूपं दृश्यते एकः सुखी अस्ति अन्यः दुःखी अस्ति एकः तत्र प्रबलः वर्तते एकः दुर्बलः वर्तते एवञ्च जगद्वैचित्र्यं धर्मेण विना अनुपपन्नं वर्तते इति चेत् न स्वाभाविकत्वेन उपपत्तेः जगद्वैचित्र्यं स्वाभाविकं तत्र चार्वाकः वदति केनेदं चित्रितं तत्र अग्निरुष्णः जलं शीतं समस्पर्शः तथा अनिलः नाम वायुः समस्पर्शः केनेदं चित्रितं तस्मात् स्वभावात् तद्व्यवस्थितिः चार्वाकः उक्तवान् स्वभावः इति यद्यपि तद् अनुपत्य तत्र सामान्यतः वयमपि वदामः कश्चन मृतः इति मन्यतां वयं किं वदामः तत्र आस्तिकः सामान्यतः भगवतः पदं प्रति गतवान् तत्र केचन शिवसायुज्यं गताः इति वदन्ति केचन तत्र विष्णुधाम गतवान् इति वदन्ति केचन
सामान्यतः स्वर्गं गतवान् किमपि नास्ति चेत् किं वदन्ति परलोकं गतवान् इति वदन्ति तस्य तस्य सिद्धान्तानुसारेण वदन्ति जनाः परन्तु नास्तिकाः किं वदन्ति नास्तिकाः तथा न वदन्ति नास्तिकाः सः प्रकृतिं गतः इति वदन्ति किल चार्वाकाः तथैव वदन्ति सर्वं प्रकृतिरेव इति यद्यपि तदनुपत्या किञ्चित् अदृष्टं कल्प्येत तथापि को धर्मः को वा अधर्मः इति विवेकाभावात् अवश्यं चोदनैव अर्थानि नीया तत्र कुसुमाञ्जलौ उक्तं तु समीचीनं तत् अयुक्तमिति नास्ति जगद्वैचित्र्य अनुपत्या किञ्चित् अदृष्टं कल्प्येत किञ्चित् अदृष्टम् अस्माभिः अवश्यं कल्पनीयमेव परन्तु तत्र विवेकः नास्ति किल कः धर्मः कः अधर्मः पश्यतु कश्चन दुःखी भवति कश्चन सुखी भवति अस्य कारणम् अधर्मः तस्य कारणं धर्मः इत्यादिकम् अस्माभिः विवेक्तुं न शक्यते अस्माभिः वक्तुं शक्यते ओ सुखम् अनुभवति तस्य कारणं धर्मः दुःखम् अनुभवति तस्य कारणम् अधर्मः इति एकान्ततः वक्तुं न शक्यते कुतः कदाचित् दुःखमपि धर्मात् भवति बालकः कश्चित् अस्ति पठति भट्टिकाव्यं पाठ्यते इति मन्यते भट्टिकाव्यं पाठ्यते भट्टिकाव्यं बहु कष्टमस्ति पठितस्य दुःखं भवति परन्तु भट्टिकाव्यं तस्य कृते पाठ्यते इति तु तस्य धर्मस्य फलं किल भट्टिकाव्यं कति जनाः पठितवन्तः परन्तु इदं दुःखमपि कदाचित् धर्महेतुकं स्यात् इति अतः किं कर्तव्यम् अथवा एवम् अर्थवर्णनं कुर्मः को धर्मः को अधर्मः इत्यत्र शेरादयः धर्माः वा न वा अस्माभिः वक्तुं न शक्यते खण्डदेवाचार्येण उक्तं सेनादयः धर्मः एव इत्येव उक्तं तामसधर्मः इत्युक्तं भाटरस्य अथवा अग्निहोत्रादिः धर्मो वा न वा अग्निशोमीय हिंसा धर्मो वा न वा इदं सर्वं कथम् अस्माभिः ज्ञातुं शक्यते चोदना बलादेव ज्ञातुं शक्यते इष्टसाधनं सर्वमपि धर्मो न या इष्टसाधनता यस्य इष्टसाधनता वेदेन बोधिता स एव धर्मः सा चेद् अंगीकृता कृतम् अर्थापत्या यदि चोदना अंगीकृता अर्थापत्या कृतम् अर्थापत्या अलम महीपाल तव श्रमेण इत्यस्ति किल कृतम् अर्थापत्या अलम अर्थापत्ति कर्तव्यं किमपि नास्ति सामान्यतो दृष्टेन वा सामान्यतो दृष्टमिति एकमस्ति सामान्यतो दृष्टं नाम अनुमानविशेषः कार्यसामान्यस्य कारणसामान्यं स्यात् पश्यतु जगद्वैचित्र्यस्य धर्मः कारणं जगद्वैचित्र्यस्य धर्मः कारणमिति विविच्य भवता कथं ज्ञातुं शक्यते जगद्वैचित्र्यं केनचित् हेतुना भवति तद् अंगीक्रियते परन्तु धर्म एव हेतु इति कथं ज्ञायते इति चेत् तत्र उच्यते सामान्यतो दृष्टम् अनुमानं कार्यं चेत् किञ्चित् कारणपूर्वकमेव भवति यद्यत् कार्यं तत् कारणपूर्वकं यद्यत् कार्यं तत् कारणपूर्वकम् इदमेव सामान्यतो दृष्टम् इत्युच्यते सामान्यतो दृष्टम् इत्युच्यते अन्ततो अनुमानमेव खलु आचार्य अनुमानमेव सामान्यतो दृष्टम् अनुमानमिति उच्यते सामान्यतः व्याप्तिं गृहीत्वा विशेषस्य अनुमानम् इति तत्र द्विधा भाष्ये व्याख्यातं पूर्ववत् शेषवत् सामान्यतो दृष्टञ्च इति सूत्रं सामान्यतो दृष्टं नाम विशेषतः व्याप्तिग्रहणं नास्ति न भवितुमर्हति सामान्यतः व्याप्तिग्रहणं भवति चेत् सामान्यतो दृष्टम् इति उक्तमस्ति द्वितीयं तत्र विवरणं वर्तते तत्र शब्देन आकाश अनुमानं शब्दः आकाशाश्रयतः इति अनुमानं कुर्मः शब्दः गुणः तस्य किञ्चित् द्रव्यम् आश्रयः स्यात् तच्च द्रव्यम् आकाशः इति भाष्यं वर्तते इच्छादयो गुणाश्च द्रव्य संस्थानाः तद् यदेषां स्थानं स आत्मा न्यायभाष्ये वर्तते इदमपि सामान्यतो दृष्टम् आहत्य इदम् अस्माभिः अवगन्तव्यं सामान्यतो दृष्ट अनुमानस्थले यत् अनुमीयते
तेन साकं विशेषरूपेण व्याप्तिग्रहणं नास्ति इति। तत्र वदति सामान्यतो दृष्ट अनुमानेन धर्मः ज्ञायते किल इति चेत् तत्र वदति सामान्यतो दृष्ट अनुमानमपि प्रयोजकं न भवति। यतः सामान्यतो दृष्ट अनुमानेन किञ्चित् कारणम् अस्ति इति ज्ञायते, धर्मविशेषः ज्ञायते वा न ज्ञायते। तत्र एकैकस्यामपि पङ्क्तौ तत्र कथं वेदान्तिभिः शास्त्रदीपिकायाः अनुसारः कृतः इति ज्ञातुं शक्यते। यद् अहं तावत् श्रीभाष्यं किञ्चित् अधीतवान्, अतः मम तु शाङ्करभाष्ये तावती किं भवति तावान् परिचयः नास्ति, तत्र दृष्टवान्। यदि कश्चन शाङ्करभाष्यं पठितवान् तेन ज्ञातुं शक्यते कुत्र कुत्र शाङ्करभाष्ये शास्त्रदीपिकायाः सम्बन्धः वर्तते। इदं वाक्यं सामान्यतो दृष्टेन वा इति अस्ति किल, इदं तु शास्त्रयोनित्वाधिकरणभाष्ये अस्ति भाष्ये। अतएव सामान्यतो दृष्टं तु ईश्वरे न प्रमाणम् इति ते लिखन्ति। शास्त्रदीपिका सावधानं दृश्यते चेत् अस्याः उपकारः ज्ञातुं शक्यते। ननु विकल्पनिमित्तं सम्बन्धग्रहणं तत् कथं प्रत्यक्षपूर्वकत्वम् इति तत्र बौद्धः पृच्छति। विकल्पनिमित्तं सम्बन्धग्रहणं तावत् सविकल्पकेन एव भवति। सविकल्पकं तु प्रत्यक्षं न भवति, निर्विकल्पकमेव प्रत्यक्षं। तर्हि प्रत्यक्षपूर्वकम् अनुमानम् इति भवता उक्तं कथं सङ्गच्छते इति पृच्छति। तत्र वदति सविकल्पकं प्रत्यक्षं न इति केन उक्तं? सविकल्पकमपि प्रत्यक्षमेव। सविकल्पकमपि अनुपरत इन्द्रिय व्यापारस्य जायमानम् अपरोक्षावभासत्वात् प्रत्यक्षमेवेति अदोषः। सविकल्पकमपि कस्य भवति? अनुपरत इन्द्रिय व्यापारस्य जायमानम्। तत्र इन्द्रिय व्यापारः न उपरतः भवति, न नष्टः, तदानीमेव सविकल्पकं जायते। सविकल्पकं कस्य जायते? अनुपरत इन्द्रिय व्यापारस्य पुरुषस्य जायते। अतः सविकल्पकमपि प्रत्यक्षमेव। तत्र उदयनाचार्येण उक्तं तृतीयस्तबके अनुमितिः प्रत्यक्षपूर्विका किल। अनुमितिः प्रत्यक्षमित्येव उच्यताम्। अनुमितिः प्रत्यक्षमित्येव उच्यताम्। कुतः? सविकल्पकं प्रत्यक्षं भवति चेत् अनुमितिः कुतः प्रत्यक्षं न भवति? निर्विकल्पक अनन्तरं सविकल्पकं भवति, सविकल्पकं प्रत्यक्षम् इत्युच्यते। तदनन्तरम् अनुमितिः भवति, अनुमितिरपि प्रत्यक्षं भवतु इति चेत् तत्र वदति इदमेव प्रमाणं। तत्र इन्द्रियस्य व्यापारः यावत् पर्यन्तम् अनुवर्तते तावत् पर्यन्तं प्रत्यक्षम्। अनुपरत इन्द्रिय व्यापारस्य पुरुषस्य सविकल्पकं जायते। अनुमितिस्तु इन्द्रिय व्यापारे सति असति च जायते। पर्वतो वन्यमानते अनुमिति यदा जायते तदानीम् इन्द्रिय व्यापारः अस्ति इति वक्तुं न शक्यते किल। अतः निर्विकल्पकमिव सविकल्पकमपि प्रत्यक्षमेव इति बौद्धं प्रति वदति। इदानीं तत्र बौद्धमतम् आरभ्यते। विकल्पश्च अपरोक्षावभासश्चेति चित्रं। तत्र भवता उच्यते सविकल्पकम् इत्युच्यते, अनन्तरम् उच्यते अपरोक्षावभासः इत्युच्यते। इदम् उभयं कथं भवति? सविकल्पकं भवति इत्युच्यते, प्रत्यक्षम् इत्यपि उच्यते। इदं तु चित्रमस्ति, आश्चर्यमस्ति। नाम सविकल्पकस्य प्रत्यक्षत्वं नास्ति। अपरोक्षम् इति स्वलक्षणम् उच्यते, तद्विषयः अवभासः अपरोक्षावभासः। इदं तु स्वारस्यं। बौद्धमते विषयनिबन्धनं ज्ञानस्य स्वरूपम्। अयं विषयः प्रत्यक्षः, तद्विषयकं ज्ञानं प्रत्यक्षम् इति रीत्या ते वदन्ति। नैयायिकादयः कथं वदन्ति तथा न वदन्ति। एक एव विषयः प्रत्यक्षज्ञानेन गृह्यते, अनुमित्या गृह्यते वा अन्येनापि ज्ञानेन गृह्यते, अवगम्यते वा? अतएव तस्य वचनं पश्यन्तु। अपरोक्षम् इति स्वलक्षणम् उच्यते। अपरोक्षम् इति शब्देन स्वलक्षणम् उच्यते। स्वलक्षणम् इति शब्दस्य अर्थः मया कदाचित् उक्तः। स्वेन लक्ष्यते, व्यावर्त्यते इति स्वलक्षणं। नाम तत्र कोऽपि धर्मः नास्ति। घटपटादीनां घटत्वपटत्वादिकं धर्मः वर्तते व्यावर्तकत्वेन, नैयायिकादिभिः उच्यते।
परन्तु स्वलक्षणं नाम व्यक्तिविशेषः। व्यक्तिविशेषः अपरोक्षम् इति हि स्वलक्षणम् उच्यते। तद्विषयः अवभासः अपरोक्षावभासः। विकल्पस्तु अभिलाप संसर्ग योग्य प्रतिभासत्वात् न स्वलक्षणं स्पृशति। विकल्पः विकल्पः नाम सविकल्पकं तत् अभिलाप संसर्ग योग्य प्रतिभासत्वात्। अभिलापः नाम वचनम्, अभिलाप संसर्ग योग्य विषयकः, प्रतिभासो नाम विषयकः। सविकल्पकम् अभिलाप संसर्ग योग्यं विषयीकरोति। तत्र अभिलापः वर्तते किल, अभिलाप संसर्ग योग्य, अत्र अभिलापस्य यः सम्बन्धः, अभिलापस्य यः सम्बन्धः तत्सम्बन्ध योग्यः योग्यः स्वलक्षण पदार्थः न भवति। अभिलाप संसर्ग योग्यः यदि स्वलक्षण पदार्थः भवति तर्हि तर्हि किं भवति, सविकल्पकमपि स्वलक्षण विषयकं स्यात्। सविकल्पकं स्वलक्षण विषयकं न भवति। स्वलक्षण विषयकं तु निर्विकल्पकमेव, स्वरूपमात्र विषयकं ज्ञानं निर्विकल्पकमेव भवति। अभिलाप संसर्ग योग्य प्रतिभासत्वात् न स्वलक्षणं स्पृशति। न हि अभिलापः स्वलक्षणं स्पृशति। अभिलापः स्वलक्षणं न स्पृशति, नाम स्वलक्षणस्य अभिलापः न भवति। नैयायिकमतेपि एवं भवति। निर्विकल्पकम् इति वदन्ति किल, निर्विकल्पके यत् विषयः भवति तत् न अभिलप्यते। मम एतादृश विषयकं निर्विकल्पकं जातम् इति कोऽपि वदति वा? अतएव निर्विकल्पक समाधिः इत्युच्यते किल। निर्विकल्पक समाधिर्नाम कः? तत् वाचा नोच्यते। निर्विकल्पक समाधौ वर्तमानः पुरुषः पश्यतु मया एतादृशम् अनुभूयते इति वदति वा? न वदति। न हि अभिलापः स्वलक्षणं स्पृशति। यदि स्पृशेत् अभिलापः, यदि स्वलक्षणं स्पृशेत् अभिलाप मात्रेणापि विना अक्षव्यापारम् अपरोक्षाभासः स्यात्। अभिलापः यदि स्वलक्षण विषयकः स्यात् तर्हि अक्षव्यापारं विनापि, अक्षव्यापारं इन्द्रिय व्यापारं विनापि प्रत्यक्षं स्यात् स्यात् न च असौ अस्ति। ज्ञायते वा? तत्र अभिलाप संसर्ग योग्यं यत् वस्तु तद्विषयक प्रतिभासः सविकल्पकमेव भवति, निर्विकल्पकं न भवति। अभिलापः स्वलक्षणं न विषयीकरोति। ज्ञायते वा? अभिलापः स्वलक्षणं यदि विषयीकरोति तर्हि अभिलापमात्रेण स्वलक्षणस्य ज्ञानं भवतु, इन्द्रियेण स्वलक्षणस्य ज्ञानं नापेक्षितं भवेत्। किं बौद्धमतम्? इन्द्रियेण प्रत्यक्षं जायते तच्च प्रत्यक्षम्, इन्द्रियेण प्रत्यक्षं जायते तच्च प्रत्यक्षं स्वलक्षण विषयकं भवति। आकारास्तावत् अभिलाप योग्याः वर्तन्ते, ते च आकाराः सविकल्पक विषयाः वर्तन्ते इति तेषाम् आशयः। तत्र प्रमाणं प्रदर्शयति अन्यथैव अग्निसंयोगात् दाहं दग्धो हि मन्यते। अन्यथा दाह शब्देन दाह अर्थः संप्रकाशते। तत्र वदति अग्निसंयोगात् दाहं दग्धो हि मन्यते। दग्धः पुरुषः दाहं मन्यते। कथं मन्यते? अग्निसंयोगात् मन्यते अन्यथैव मन्यते। दाहानुभवः यः अस्ति सः अन्यः, वचनेन दाहानुभवः यः अस्ति सः अन्यः। ओ तत्र गृहं दहति, पावकः गृहं दहति, गृहं दह्यते इति कश्चन अस्माकं सविधे वदति। तदानीम् अस्माकं यः अनुभवः दाहविषयकः अनुभवः वर्तते सः अनुभवः अन्यः। स्वयमेव दाहं यदि वयम् अनुभवामः तदानीम् अनुभवः एतादृशः एव भवति वा? अन्यः भवति। एवञ्च स्वलक्षणं तावत् वस्तु, स्वलक्षणविषयकः यः अनुभवः, स्वलक्षणविषयकः यः अनुभवः सः अन्यः। अभिलापः अन्यविषयकः भवति, अभिलापः स्वलक्षणविषयकः न भवति इति उच्यते। तस्मात् अभिलापाः तावत् न विशदाकारम् अवभासयन्ति।
तत् समानविषयाः विकल्पाः अपि अभिलापाः यथा वा विशदाकाराः न भवन्ति अभिलापाः विशदाकाराः न भवन्ति अभिलापाः विशदावभासं न कुर्वन्ति तद्वत् अभिलाप समानाकार सविकल्पकमपि विशदावभासरूपं न भवति इति तत्र उच्यते परन्तु लोके विस्फारिताक्षस्य विस्फारिताक्षरव स्पष्टोर्थः तत्र भाषायां नन्न कण्ण तरंदु पाकरान विस्फारिताक्षस्य गौरयम् इति विकल्पः विशदावभासः सः समानकाल विशदावभास निर्विकल्पक संसर्ग कृतः तत्र गौरयम् इति विकल्पः वर्तते अयं विकल्पः विशदावभासः वर्तते अयं विकल्पः विशदावभासः वर्तते विशदावभासः वर्तते तत् समान विषयक सविकल्पकमपि विशदावभासरूपं भवतु इति चेत् पुनः वदामि गौरयम् इति विकल्पः विशदावभासः भवति अतः सविकल्पकं विशदावभासरूपम् इति शंका समाधानं वदति सविकल्पकं विशदावभासरूपं न तत् समानकाले विशदावभासरूपं निर्विकल्पकम् अस्ति तस्य संबंधेन सविकल्पकं विशदावभासमेव लक्ष्यते इति तदभावे अभिलापमात्रे अनुमाने च विकल्पाकार प्रतिभासे वैशद्याभावात् पश्यतु सविकल्पकं निर्विकल्पक रूपं यदि विशदावभासं तत्संबंधेन विशदावभासमेव लक्ष्यते यदि सविकल्पकं स्वयमेव विशदावभासमिति भवान् आगृह्णाति तर्हि अनुमितिः अस्ति अभिलापः वर्तते तत्रापि गौरयम् इति समानाकारत्वं वर्तते किल तत्र वैशद्यं कुतो नास्ति निर्विकल्पक संबन्धः भावात् निर्विकल्पक संबन्धः वर्तते इति कृत्वा वैशद्यं भवति विशदाकारत्वं भवति अयं गौः इति सविकल्पकस्य तस्मात् निर्विकल्पकमेव प्रत्यक्षम् अतः निर्विकल्पकमेव प्रत्यक्षं तत्रैव हि विशदस्य स्वलक्षणस्य अवभासः निर्विकल्पकमेव प्रत्यक्षं निर्विकल्पके एव विशदस्य स्वलक्षणस्य अवभासः भवति इत्युक्तं मैवम् इत्यनेन अस्य बौद्धमतस्य खण्डनं क्रियते निर्विकल्पकम् इव सविकल्पकमपि प्रमाणमेव विस्फारिताक्षस्य यद् ज्ञानं भवति अयं गौरिति ज्ञानं विशदाकारं ज्ञानं तत् अन्य संसर्ग कृतम् अन्यो नाम निर्विकल्पकं निर्विकल्पक संसर्ग कृतत्वात् सविकल्पके कदाचित् विशदावभासत्वं प्रतीयते इति उक्तं भवता तत्र किमपि प्रमाणं नास्ति इति वदति श्वः पश्यामः।